नेट मेरा ठीक नहीं चल रहा अभी, इसलिए दिक्कत हो रही है। क्या है? हाँ, इदानीं हो गया। इदानीं चैत्रेण ग्रामः गम्यते इत्यत्र कथं बोधः? चैत्रेण इत्यत्र प्रकृत्यर्थः चैत्र पदार्थः, ता प्रत्यार्थः एकत्वम् आश्रयत्वञ्च। इदानीम् एकत्वं प्रकृत्यर्थे विशेषणम्, अतः एकत्व विशिष्टः चैत्रः। पुनः प्रथमान्तार्थस्य चैत्र पदार्थस्य निरूपितत्व संबंधेन ता प्रत्यार्थे आश्रयतायाम अन्वयः। आश्रयता तावत्, आश्रयता इति न आधेयता, आधेयत्वम् अर्थः। आधेयता तावत् पुनः स्वरूप संबंधेन ते प्रत्यार्थे कृतौ अन्वेति। एवं अन्वयः भवति एकत्व विशिष्टः यः चैत्रः तन्निरूपिता जा आधेयता तादृश आधेयता विशिष्टा कृतिः तस्यामेव कृतौ ते प्रत्यार्थस्य वर्तमान कालस्य अन्वयः। एवंच एकत्व विशिष्टः यः चैत्रः तन्निरूपिता जा आधेयता तादृश आधेयता विशिष्टा वर्तमान काल की या कृतिः तादृश कृतिजन्यः संयोगजनकः यः व्यापारः पुनः तस्य व्यापारस्य ते प्रत्यार्थे कर्मत्वे अन्वयः। कर्मत्वं नाम आश्रयत्वं, तत्र आश्रयत्वे व्यापार तत्र किं भवति? कर्म प्रत्ययस्थले यतः धातोः फले व्यापारे खंडशक्तिः वर्तते, अतः ईदृशे स्थले कर्म प्रत्ययस्थले फलस्य प्राधान्यं व्यापारस्य च विशेषणत्वम्। अतः एवं कर्तव्यम् एकत्व विशिष्टः यः चैत्रः तन्निरूपिता जा आधेयता तादृश आधेयता विशिष्टा या कृतिः तज्जन्यः यः व्यापारः तादृश व्यापारजन्यः यः संयोगः तस्य संयोगस्य पुनः ते प्रत्यार्थे आश्रयतायाम अन्वयः। आश्रयतायाश्च पुनः स्वरूप संबंधेन प्रथमान्तार्थे ग्राम पदार्थे अन्वयः। मध्ये क्वचित् विक्षेपः जातः, पुनरेकवारं वदामि। अत्र चैत्रेण ग्रामो गम्यते इत्यत्र ते प्रत्यार्थः जगदीशमते कर्मत्वं कर्तृत्वं। कर्मत्वं नाम आश्रयत्वं, कर्तृत्वं नाम कृतिः। कृतिस्तावत् धात्वर्थे व्यापारे जन्यत्व संबंधेन विशेषणम्। धात्वर्थ व्यापारः कर्म प्रत्ययस्थले पुनः जन्यत्व संबंधेन संयोगे फले विशेषणम्। पुनः पूर्वं तु मया तत्र विपरीतम् उक्तम्। इदानीं संयोगस्य अनुकूलत्व संबंधेन व्यापारे अन्वयः नास्ति, अपितु व्यापारस्य जन्यत्व संबंधेन अस्माभिः संयोगे अन्वयः कार्यः। येषां मते फलस्य द्वेधा भानं तेषां मते तु तथा कर्तुं शक्यते। संयोगजनकः व्यापारः इति बोधः। पुनः चैत्रेण इत्यत्र ता प्रत्यार्थः आधेयत्वम्। अन्वयः कथं भवति? तत्र एकत्व विशिष्टः यः चैत्रः तन्निरूपिता जा आधेयता तादृश आधेयता विशिष्टा वर्तमान काल की या कृतिः तज्जन्यः यः व्यापारः तज्जन्यः यः संयोगः तन्निरूपिता जा आश्रयता आश्रयतावान् एकत्व विशिष्टः ग्रामः इति बोधः तन्मते जायते। इदानीम् इदमेव वक्तव्यम्। इयान भेदः गदाधर मते चैत्रेण इत्यत्र ता विभक्त्यर्थः कर्तृत्वं कर्तृत्वं नाम कृतिः, किन्तु एतन मते चैत्रेण इत्यत्र ता प्रत्यार्थः आधेयत्वम् इति वक्तव्यम्। कृतिस्तावत् कर्म प्रत्ययस्थलेपि ते प्रत्यार्थः। पुनश्च तन्मते इदं भाति कर्म प्रत्ययस्थले गदाधर मते ते प्रत्यार्थः वर्तमान कालः धात्वर्थ व्यापारे अन्वेति। एतन मते इदम आयाति सुस्पष्टतया प्रतिपादितं कर्म प्रत्ययस्थलेपि ते प्रत्यार्थ कृतौ एव वर्तमान कालस्य अन्वयः। इदं मतं शब्द शक्ति प्रकाशिकायाम् आख्यातार्थ निरूपणे वर्तते। अन्यदपि मतं यथा गत दिने अस्माभिः चर्चितं। कस्यचिद् मते नैयायिकस्य मते ते प्रत्यार्थस्य वर्तमान कालस्य चैत्रेण इत्यत्र या तृतीयायाः यस्तावत् अर्थः कृतिः कर्तृत्वं तस्मिन्नेव कालान्वयः कृति पदार्थेव कालान्वयः तैः अंगीक्रियते। तस्य इदं मतं तदा प्रतिभाति शब्द शक्ति ग्रंथावलोकनेन। किं भाति? दिधीतिकारस्य रघुनाथ शिरोमणेः इदं मतं प्रतिभाति।
खंडनावसरे कालान्वयः यदा प्रतिपादितः जगदीशेन तदा तत्र मतं लिखितं। किं लिखति तत्र? यदि कृतिः ते प्रत्यार्थः नाङ्गीक्रियते, चैत्रेण इत्यत्र ता प्रत्यार्थः कृतिः अङ्गीक्रियते, तदा तु ते प्रत्यार्थ कालस्य स्वप्रकृत्यर्थे अन्वयं विहाय अन्येन पदेन उपस्थापिते कृति पदार्थे अन्वयः करणीयः भवति, तन्न युक्तम्। अतः कृतिरपि ते प्रत्यार्थः इति मतमेव अंगीकृतम्। अतः इदानीं दिधितिकारस्य मते ते प्रत्यार्थः वर्तमानकालः चैत्रेण इत्यत्र या तृतीया तया तृतीयया उपस्थापिता या कृतिः तस्यां कृतौ कालान्वयः भाति। अतः तन्मते बोधः भवति एकत्व विशिष्टः यः चैत्रः तन्निष्ठा वर्तमान काल की कृतिः तज्जन्यः यः व्यापारः तादृश व्यापारजन्यः यः संयोगः तन्निरूपिता याश्रयता तदवान् एकत्व विशिष्टः ग्रामः इति बोधः भाति। अन्ते आहत्य बहवः विषयात्र प्रतिपादिता। विशिष्य कर्म प्रत्ययस्थले मतत्रयं प्रतिपादितम्। एकं मतं गदाधरस्य, द्वितीयं मतं जगदीशस्य, तृतीयं मतं दिधितिकारस्य इति मतत्रयम् अस्माभिः दृष्टम्। गदाधर मते गम्यते इत्यत्र ते प्रत्यार्थः कर्मत्वं, तच्च कर्मत्वं फलरूपम् आश्रयत्वरूपं वा। वर्तमान कालस्य अन्वयः तन्मते धात्वर्थे व्यापारे भाति। चैत्रेण इत्यत्र तृतीयार्थः कर्तृत्वं, कर्तृत्वञ्च कृतिः इति मतं गदाधरस्य भाति। जगदीशस्य मते इदं भाति चैत्रेण ग्रामो गम्यते इत्यत्र ते प्रत्यार्थः कर्मत्वं कर्तृत्वं। यद्यपि व्याकरण दिशा अन्यथा प्रतीयते, एकस्यैव ते प्रत्ययस्य कर्मत्वं कर्तृत्वम् अर्थद्वयं तैः प्रतिपादितं, किन्तु तत्र समन्वयः तैः कृतः वर्तते, स ग्रन्थः द्रष्टव्यः। एवञ्च कर्तृत्वं कृतिः कर्म प्रत्ययस्थले ते प्रत्यार्थः न तु टा विभक्त्यर्थः। एवञ्च शब्द शक्ति प्रकाशिकाकारस्य मते ते प्रत्यार्थः या कृतिः सा कृतिः धात्वर्थ व्यापार विशेषणतया भासते, तस्यामेव कृतौ वर्तमान कालस्य अन्वयः इति भाति। चैत्रेण इत्यत्र यस्तावत् टा प्रत्यार्थः ता प्रत्ययः तेन टा प्रत्ययेन आश्रयत्वम् इति लिखितं, तस्य अभिप्रायः आधेयत्वम् इति ज्ञेयम्। अन्वयः अस्माभिः प्रोक्तमेव। एकत्व विशिष्टः यः चैत्रः तन्निरूपिता जा आधेयता तादृशाधेयता विशिष्टा या कृतिः वर्तमान कालिकी कृतिः तज्जन्यः यः व्यापारः तज्जन्यः यः संयोगः तन्निरूपिता जा आश्रयता तदवान् एकत्व विशिष्टः ग्रामः इति बोधः तन्मते भाति। एवं प्रकारेण तत्र तत्र स्थले नैयायिकानां परस्परं कालविषये कश्चन विवादः अस्माभिः दृष्टः वर्तते, तद्विषये मया किञ्चित् निवेदितं। पुनः इदानीं प्रकृतम् अनुसरामः। प्रकृतग्रन्थं मतद्वयम् अस्माभिः प्रतिपादितम्। एकं मतं वैयाकरणस्य, अपरञ्च मतं नैयायिकस्य। अवसरः आसीत् व्यापार मुख्य विशेष्यकः शाब्दबोधः अस्माभिः वैयाकरणैः अङ्गीक्रियते। अतएव पचति व्रजति इत्यनयोः एकवाक्यत्वं नास्ति, किन्तु नैयायिकाः प्रथमान्तार्थ विशेष्यकं बोधं वदन्ति। तन्मते पचति व्रजति इत्यनयोः एकवाक्यत्वं प्रतिपादितं। कथं प्रतिपादितं स विषयः मया प्रोक्तः एव। तन्मते प्रथमान्तं पदं यदा अध्याह्रियते तदा विक्लित्यनुकूल व्यापारानुकूल वर्तमानकालिक कृत्याश्रयः चैत्रः कीदृशः वर्तते? संयोगानुकूल व्यापारानुकूल वर्तमानकालिक कृत्याश्रयः। एवञ्च एक मुख्य विशेष्यक शाब्दबोधजनकत्वेन पचति व्रजति इत्यनयोः एकवाक्यत्वम् आपादितम् आसीत्। मन्मते तु तथा नास्ति। अस्माकं मते तु किं भवति? तत्र व्यापारः एव मुख्यः विशेष्यः। एवञ्च संयोगानुकूल व्यापारस्य कर्तृतया तत्र विक्लित्यनुकूल व्यापारे अथवा विक्लित्यनुकूल व्यापारस्य
कर्तृत्वेन संयोगानुकूल व्यापारे वा अन्वयः बाधितः इति कृत्वा पचति व्रजति इत्यनयोः एकवाक्यत्वं न भवति। एवमेव प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः यदा अङ्गीक्रियते तदापि दूषणं, प्रत्ययार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदापि अनयोः पदयोः एकवाक्यत्वम् आपादितं वर्तते। इदानीं यद्वाक्यं मूले दत्तमस्ति तद्वाक्यम् अधिकृत्य विचारयामः। पक्षद्वयस्य खण्डनं वैयाकरणैः अत्र विधीयते। एकः पक्षः वर्तते सामान्यनियमः प्रत्ययार्थ मुख्य विशेष्यकः शाब्दबोधः। अयमपि पक्षः तिङन्तस्थले अस्माभिः नाङ्गीक्रियते। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अयमपि पक्षः खण्डनीयः। अतः पक्षद्वयस्य अत्र खण्डनं वर्तते द्वाभ्यां वचनाभ्याम्। एकं तावत् क्रियाप्रधानम् आख्यातम् इति भाष्यकारस्य वचनं, द्वितीयं वचनं वर्तते भावप्रधानम् आख्यातम् इति यास्कस्य वचनं। अतः आभ्यां वचनाभ्याम् अस्माभिः तिङन्तस्थले प्रत्यार्थ प्राधान्यम् औत्सर्गिकं यथा खण्डितं तथैव नैयायिकानां प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अपि खण्डितः वर्तते। इदानीं वैयाकरणैरुच्यते यथा पचति व्रजति अनयोः एकवाक्यत्वं स्यात्, यत्र च एकवाक्यत्वम् इष्यते तत्र एकवाक्यत्वं न स्यात्। कुत्र? इदानीम् अवसरः आगतः। पश्य मृगो धावति इति वाक्यं दत्तमस्ति। इदानीं सर्वे शृण्वन्तु। अत्र यद्यपि बहवः अत्र विषयाः सन्ति, अतएव शनैः शनैः अत्र अहं वदामि। महान् कोलाहलः शाब्दबोधे, विशिष्य नैयायिकानां कालविषये संख्याविषये, तथापि अहं प्रयते। पश्य मृगो धावति इदं यत् वाक्यं वर्तते, अयं यः पदसमूहः तस्य पदसमूहस्य वैयाकरणैः एकवाक्यत्वम् अङ्गीक्रियते। इयञ्च एकवाक्यता व्यापार मुख्य विशेष्यक शाब्दबोधे एव संभवति। यदि प्रत्यार्थ विशेष्यकः शाब्दबोधः अङ्गीक्रियते, अर्थात् प्रकृति प्रत्ययौ साहार्थं ब्रूतः, तत्र प्रत्यार्थस्य प्राधान्यम् इति औत्सर्गिकः नियमः आख्यातस्थले अस्माभिः अङ्गीक्रियते, तदापि पश्य मृगो धावति इत्यत्र एकवाक्यता न भवति। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते, तदापि पश्य मृगो धावति इत्यत्र एकवाक्यता न सिद्ध्यति। इदं वाक्यं कुत्र आगतं, किम् अस्य तात्पर्यम् इति सर्वत्र लिखितं वर्तते। प्रायेण अस्माभिरुच्यते इदं वाक्यं भाष्ये आगतं, भाष्यकारेण प्रदत्तम् इदं वाक्यं। वस्तुतः तथा नास्ति। इदं वाक्यं क्रियासमुद्देशे भर्तृहरिणा उक्तं वर्तते। अत्र एकवाक्यत्वं तैः प्रतिपादितं वर्तते। तत्तुल्यं वाक्यं भाष्यकृता भाष्ये दत्तम् इति अन्यत्। अतः पश्य मृगो धावति इदं वाक्यं भाष्यकृता दत्तं प्रायेण तत्र तत्र लिखितमस्ति, किन्तु भाष्ये इदं वाक्यं नास्ति। अपि तु वाक्यमिदं हरिणा क्रियासमुद्देशे 51तमः यः श्लोकः वर्तते, तस्मिन्नेव श्लोके इदम् उदाहरणं हरिणा दत्तमस्ति। अस्तु, अत्र पश्य मृगो धावति इत्यस्य एकवाक्यत्वम् अस्माभिः अङ्गीक्रियते। तच्च एकवाक्यत्वं प्रथमान्तार्थ मुख्य विशेष्यके शाब्दबोधे न संभवति, अथवा प्रत्यार्थ विशेष्यकः बोधः तिङन्तस्थले आख्यातस्थले अङ्गीक्रियते, तदापि शाब्दबोधः न समुत्पद्यते। अत्र अस्माकं मते कीदृशः बोधः, नैयायिकानां मते कीदृशः बोधः, स बोधः इदानीं प्रतिपादनीयः। अस्माभिः वैयाकरणैः अत्र यदा क्रियामुख्य विशेष्यकः बोधः अङ्गीक्रियते, तदा कीदृशः शाब्दबोधः, तं शाब्दबोधम् इदानीं वर्णयामि। पश्य एकं पदं तिङन्तं, मृगः इति प्रथमान्तं पदं, धावत् इति तिङन्तपदम्। अत्र एकवाक्यता द्वेधा दृश्यते, पदैकवाक्यता, वाक्यैकवाक्यता। अत्र प्रकृते वैयाकरणाः पदैकवाक्यतां मन्यन्ते। यद्यपि वाक्यैकवाक्यता नैयायिकानां मते संभवति, तदहम् अग्रे प्रतिपादयामि, किन्तु इदानीं पदैकवाक्यता
अंगीकरणीयः। शाब्दबोधः कथं पश्यतु। मृगः धावति पश्य। मृगः इत्यत्र प्रथमान्तं पदं, सक्तं पदम् इति अंगीकुर्मः तदा पदद्वयं भवति। मृगेति प्रातिपदिकं सुप्रत्ययश्च। सुप्रत्ययेन एकत्वं प्रतिपाद्यते, मृगपदेन मृगपदार्थः। एकत्वं तावत् विशेषणतया वेति। एकत्व विशिष्टः मृगः, मृगः इति सुबन्तेन ज्ञायते। धावति इत्यत्र धातुः प्रत्ययश्च। धात्वर्थः अत्र धावनानुकूलः व्यापारः। धावनानुकूलः व्यापारः नाम सर्वत्र धावनानुकूलः व्यापारः यत्र फलस्य सुस्पष्टतया प्रतीतिर्न भवति, ज्ञानं वा न भवति, तत्र अस्माभिः गमनानुकूलः व्यापारः, पाकानुकूलः व्यापारः इति उच्यते। धावनानुकूलः व्यापारः इत्यत्र किं फलं, कश्च व्यापारः स्वस्पष्टतया न प्रतीयते। अतः धावनमपि संयोगानुकूल व्यापार एव। तत्र विलक्षणः कश्चन व्यापारः तावान् भेदः। अतः धावनं संयोगानुकूलः व्यापारः। प्राचां मते संयोगः व्यापारः इमौ द्वौ धात्वर्थौ वर्तते। ति प्रत्यार्थः कर्ता अथ च वर्तमानकालः एकत्वञ्च। इदानीं किं भवति, किं कर्तव्यम् अस्माभिः, अन्वयः पूर्वं द्वयोः वक्तव्यः। तत्र एकत्व विशिष्टः यः चैत्रः स चैत्रः, ति प्रत्यार्थे एकत्व मृगः, एकत्व विशिष्टः यः मृगः स मृगः, एकत्व विशिष्टे ति प्रत्यार्थे कर्तरि अभेदेन अन्वेति। अतः एकत्व विशिष्टः यः मृगः तदभिन्नः एकत्व विशिष्टः कर्ता। यतो हि ति प्रत्यार्थः एकत्वं, ति प्रत्यार्थे कर्तरि समवाय संबंधेन विशेषणम्। पुनः ति प्रत्यार्थस्य एकत्व विशिष्टस्य कर्तुः वृत्तित्व संबंधेन संयोगानुकूल व्यापारे अन्वयः भवति, अर्थात् धात्वर्थे व्यापारे अन्वयः। एवञ्च एकत्व विशिष्टः यः मृगः तदभिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः व्यापारः। तस्मिन्नेव धात्वर्थ व्यापारे संयोगः जन्यजनक भाव संबंधेन फलम् अन्वेति, अनुकूलत्व संबंधेन अन्वेति। एवञ्च संयोग जनकः पुनः वर्तमान कालः ति प्रत्यार्थः यथा गत्तिने प्रतिपादितं वृत्तित्व संबंधेन भेद्य भेदक भाव संबंधेन अवच्छेद्यावच्छेदक भाव संबंधेन वा व्यापारे अन्वेति। एवञ्च अर्थः भवति वर्तमान कालावच्छिन्नः वर्तमान काल भेद्यः वर्तमान काल वृत्तिर्व्यापारः। आहत्य बोधः भवति एकत्व विशिष्टः यः मृगः तदभिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमान काल वृत्तिः संयोग जनकः व्यापारः मृगो धावति इति खंडवाक्यात् बोधः जातः। वैयाकरणानां नये व्यापार मुख्य विशेष्यकः बोधः। इदानीं पश्य इति पदं वर्तते। पश्य इति लोट् लकारः मध्यम पुरुषः एकवचनं। धातुः दृश् धातुः। प्रत्ययः यद्यपि नास्ति तथापि तस्य स्मरणमस्ति, प्रत्यार्थः अंगीकार्यः। अत्र दृश् धात्वर्थः वैयाकरणानां मते प्रत्यक्षानुकूल व्यापारः दर्शनानुकूल व्यापारः। यद्यपि उच्यते दर्शनानुकूल व्यापारः, किन्तु एवं न वाच्यं। सर्वत्र अस्माभिः फलम् अवश्यं वाच्यं। कीदृशं फलम्? अतः पश्य इत्यत्र फलं लौकिकं चाक्षुष प्रत्यक्षम्। अतः एवं वक्तुं शक्यते फलं चाक्षुष प्रत्यक्षं चाक्षुष ज्ञानम्। पुनश्च व्यापारः लोडर्थः तावत् कर्ता एकत्वम्। अत्र कालस्य प्रतीतिर्नास्ति, अपितु प्रेरणा अर्थः लोडर्थः। अन्वयः कथं भवति? धात्वर्थस्य चाक्षुष प्रत्यक्षस्य अनुकूलत्व संबंधेन धात्वर्थे व्यापारे अन्वयः। अतः चाक्षुष प्रत्यक्षानुकूल व्यापारः सामान्य भाषायां यथा उच्यते दर्शनानुकूल व्यापारः। अत्र दर्शनं चाक्षुष प्रत्यक्षं तदपि लौकिक विषयताशाली चाक्षुष प्रत्यक्षम्। एवञ्च दर्शनानुकूल व्यापारः। पुनः ति प्रत्यार्थः प्रेरणा कुत्र अन्वेति? तदा अस्माकं मते प्रत्यार्थ प्रेरणा धात्वर्थे अन्वेति। पुनः किं भवति? पश्य इत्यत्र मध्यम पुरुषः, अतः त्वम् इति पदम् अध्याह्रियते। एवञ्च युष्मदर्थः कर्ता, स च युष्मदर्थः तत्र सी प्रत्यार्थे एकत्व विशिष्टे कर्तरि अभेदेन अन्वेति।
एवंच युष्मदर्था अभिन्नः एकत्व विशिष्टः यः कर्ता तस्य कर्तुः वृत्तित् संबंधेन चाक्षुष प्रत्यक्षानुकूल व्यापारे दर्शनानुकूल व्यापारे अन्वयः लोडर्थ प्रेरणायापि विषयता संबंधेन दृश्यधात्वर्थे व्यापारे अन्वयः एवंच पश्य त्वं पश्य इत्यनेन बोधः भवति कः बोधः युष्मदर्था अभिन्नः एकत्व विशिष्टः यः कर्ता तद्वृत्तिः प्रेरणा विषयीभूतः दर्शनानुकूल व्यापारः इति बोधः भवति। अथवा सामान्य भाषायाम् इदं वक्तुं शक्यते त्वत्कर्तृकं प्रेरणा विषयीभूतं दर्शनं सर्वत्र लिख्यते किन्तु अनया रीत्या प्रतिपादने इदं न भाति दृश्यधात्वर्थः कः लोडर्थः